सन्मान्य संस्कृत भारती अध्यक्ष नटेश महोदय उत्साहस्य उत्सेकरूपः संस्कृतानुरागी लक्ष्मीनारायण महोदय तथैव अत्र उपस्थिताः सर्वे कार्यकर्तृमित्राणि त्रिभ्यः दिनेभ्यः या अत्र वार्षिकी राष्ट्रीय गोष्ठी प्रवृत्ता तां गोष्ठीम् अधिककालं यावत् अहं पृष्ठतः उपविश्य पश्यन् आसम्। श्रावं श्रावं दर्शं दर्शं ममापि आनन्दः जातः। आनन्दः एतदर्थं यत् कार्यकर्तारः कियन्तः प्रबुद्धाः इति दर्शनेन श्रवणेन किंच लक्ष्यकेन्द्रितं विषयकेन्द्रितं चिन्तनं सामूहिकं चिन्तनं सर्वेषां सहभागः किंच विषयस्य प्रत्येकं विषयस्य विदलीकृत्य सूक्ष्मपर्यन्तं चिन्तनं पुनः ऐकमत्येन निर्णयः इत्येवं प्रकारेण एषा वार्षिकी गोष्ठी अत्यन्तं सुसम्पन्ना किंच नेयम् अपि नेयम् इति टेक अवे इति नेयम् अपि अत्र बहूनि नेयानि अपि अद्य उपसंहार संदर्भे दृष्टानि। करणीयानि कार्याणि अग्रिमवर्षे कानि इति स्पष्टानि अभवन्। तान्यपि कार्याणि वयं मनसि स्थापितवन्तः। किंच एतस्याम् अमेरिका भूम्यां कार्यारम्भानन्तरं 20 वर्षाणि इदानीं जायमानानि सन्ति। तस्मिन् सन्दर्भे तम् अवसरं वयं केन प्रकारेण अस्माकं कार्यस्य द्विगुणीकरणाय वयं केन प्रकारेण चिन्तयितुं शक्नुमः इति तस्यां दिशि अपि अत्र चिन्तनं जातमस्ति। यद्यपि बहुविधान् कार्यक्रमान् वयम् अग्रिमवर्ष सन्दर्भे चिन्तितवन्तः तेषु वयम् इदानीं किञ्चित् साहसम् इति यत् भारतीय भाषासु लोकभाषासु कथ्यते तद्वत् तादृशरूपेण किञ्चित् भव्यचिन्तनं कर्तुं यदि शक्नुयाम तर्हि वयं दिव्यसृष्टिं कर्तुं शक्नुयाम। भव्यचिन्तनं यदि कर्तुं शक्नुयाम तर्हि दिव्यसृष्टिं कर्तुं शक्नुयाम। जीवनं भव्यं भवति चेदपि न पर्याप्तं, तत् दिव्यमपि भवेत्। उभयमपि साधयितुम् अत्र एतस्मिन् कार्ये अवसरः अस्ति। यत् संस्कृतकार्यं वयं जीवनस्य प्रधानतमकार्यरूपेण स्वीकृतवन्तः, एतस्य संस्कृतकार्यस्य महत्त्वं तादृशम् एव अस्ति येन भव्यत्वं दिव्यत्वम् उभयमपि साधयितुं शक्यते। एकया दृष्ट्या न बहुभिः दृष्टिभिः अहम् अनुभवामि यत् अस्माकं संस्कृत भारती माध्यमेन क्रियमाणम् एतत् कार्यम् इतिहासस्य परिवर्तनात्मकं कार्यमिदम्। परिवर्तनस्य बहवः घट्टाः। एकम् उदाहरणं वक्तव्यं चेत् यदारभ्य यूरोप भारते संस्कृतम् अभ्यजानात् अभिज्ञानम् अकरोत् तदारभ्य संस्कृतग्रन्थानां यूरोपीय भाषासु अनुवादः प्राचलत् अद्यपर्यन्तम्। पश्चात् भारते अपि भारतीय भाषासु संस्कृतग्रन्थानाम् अनुवाद परंपरा आरब्धा। एषा अनुवाद परंपरा संस्कृत ग्रंथानां इतर भाषाभिः अनुवादस्य व्यवस्था परंपरा
प्राचीना न, केवलं 200 वर्षपुरातनी। ततः पूर्वं संस्कृतग्रन्थानाम् अनुवादः न प्रचलति स्म। संस्कृतग्रन्थानां संस्कृतव्याख्यानं प्रचलति स्म। टीकाः संस्कृतेन टीकाः भवन्ति स्म। परन्तु यूरोपीयाः यूरोप् मध्ये संस्कृतवाङ्मयस्य परिचयं कारयितुम् इष्टवन्तः। अतः फ्रेंच, जर्मन, इंग्लिश इत्यादि भाषाभिः संस्कृतकृतीनाम् अनुवादं कृतवन्तः। ताम् अनुवाद परम्पराम् अनुसरन्तः एव, अपि च आङ्ग्लभाषाम् अनुवादमाध्यमेन पाठितवन्तः भारते इति कारणेन संस्कृतमपि अनुवादेन पाठितवन्तः। तेन एवं त्रिभिः कारणैः संस्कृतग्रन्थानां यूरोपीयभाषासु अनुवादः, आङ्ग्लभाषायाः अनुवादपद्धत्या पाठः, पुनश्च संस्कृतस्य अनुवादपद्धत्या पाठः इत्यनेन कारणेन पश्चात् भारते अपि भारतीय संस्कृत विद्वांसः अपि संस्कृतकृतीनां सर्वासां भारतीय भाषासु अनुवादं कृतवन्तः। सा परंपरा इदानीमपि प्रचलति। परिणामः कः अभवत्? परिणामः एषः यत् जनाः अनुवादं पठितवन्तः, न तु संस्कृतम्। इदानीमपि जनाः गीतायाः अनुवादं पठन्ति, न तु गीताम्। 200 वर्षाणाम् इतिहासः एषः। संस्कृतकृतीनाम् इतरभाषासु अनुवादस्य इतिहासः एषः। इदानीं वयं यत् कार्यं कुर्मः, एतेन कार्येण एतस्याः अनुवादपरम्परायाः समूलनाशः भविष्यति। कथं? वयं संस्कृतं पाठयामः। यः संस्कृतं जानाति सः पश्चात् अनुवादं न पठति, मूलं पठति। डुप्लिकेट् किमर्थं? मूलमेव सः। एवं तदस्माकं कार्यमपि। इदानीं तावत् जनानां गीता आवश्यकी, परन्तु गीतायाः भाषा न। वेदान्तम् आवश्यकं, वेदान्तं बोधयन्ति, परन्तु वेदान्तस्य भाषां न बोधयन्ति। आयुर्वेदः आवश्यकः, आयुर्वेदस्य भाषा न। योगः आवश्यकः, योगस्य भाषा न। इत्येवं स्थितिः अस्ति। परन्तु वयं संस्कृतेन गीतां दद्मः, संस्कृतेन वेदान्तं दद्मः, संस्कृतेन योगं दद्मः, संस्कृतेन आयुर्वेदं दद्मः, संस्कृतेन नाट्यं दद्मः, संस्कृतेन सर्वविधज्ञानं दद्याम। एवं अनुवादपरम्परायाः इतिश्री भवेत्। पुनश्च इदानीं परिवर्तनं। यथा 200 वर्षपूर्वं 300 वर्षपूर्वं भारते संस्कृतग्रन्थानां संस्कृतेन अवगमनम्, अध्ययनं, पाठनं, पठनं, प्रवचनं प्रचलति स्म, तस्याः खण्डितपरम्परायाः वयं पुनरुज्जीवनं करिष्यामः। एतदेकं महत् परिवर्तनं। परन्तु एतेन सह अस्माकं चिन्तनं कीदृशं? स्थितजलवत् अस्माकं चिन्तनं न। स्थितं जलं तत्र कलुषितं भवति। वयं जलप्रवाहं न स्थगयामः। इदानीं यः प्रवाहः स्थगितः अस्ति, तं स्थगितं जलप्रवाहं पुनः प्रवाहयामः। कथं? भारते यत् संस्कृतेन ज्ञाननिर्माणम् इति अनूदितशब्दः, आङ्ग्लभाषायाः नालेज् क्रियेशन् इति यदस्ति, संस्कृते प्राचीनशब्दः तथा ज्ञाननिर्माणम् इति नासीत्। ज्ञानस्य आविष्कारः, ज्ञानस्य प्रकाशः, अनूदितशब्दमहं वदन्नस्मि। इदानीं प्रवाहः पुनः गच्छेत्। कथं? विचाराणां सर्वदा आदानप्रदानं भवति स्म। संस्कृतवाङ्मये
द्विशतवर्षपूर्वतन कालं पश्यति चेत् प्राचीनकालादारभ्य अपि 17 शताब्दपर्यन्तं संस्कृतवाङ्मये एवम् आसीत् यत् भारते सर्वदा विचाराणाम् आदानप्रदानं, भाषाणां मध्ये विचाराणाम् आदानप्रदानं भवति स्म। संस्कृतवाङ्मये विद्यमानविचाराः भारतीयभाषावाङ्मये आगच्छति स्म। भारतीयभाषावाङ्मये ये विचाराः उत्पन्नाः मथिताः ते संस्कृतग्रन्थेषु आगच्छन्ति स्म। एवं द्विमुख विचारप्रवाहः आसीत् संस्कृतात् इतरभारतीयभाषासु, इतरभारतीयभाषाभ्यः संस्कृते इति एवं सजीवरूपेण द्विमुखरूपेण विचारप्रवाह आदानप्रदानं भवति स्म। परन्तु गत 200 वर्षेषु एकमुखप्रवाहः आसीत्, संस्कृतात् अन्यभाषासु गतम्। इदानीं वयम् इतरभाषासु विद्यमानकृतीनां संस्कृतानुवादं कृत्वा तत्र विद्यमानं ज्ञानं संस्कृते आनयामः। पुनश्च प्राचीनपरम्परायाः उज्जीवनं कुर्मः। एवम् इदानीम् अहम् इतिहासपरिवर्तनस्य निर्णायकघट्टस्य उदाहरणद्वयम् उक्तवान्। एतादृशानि अन्यानि अपि बहूनि उदाहरणानि सन्ति। खण्डितपरम्परायाः उज्जीवनमात्रं न, अद्य विश्वे एव बौद्धिकसङ्घर्षः प्रचलति। बौद्धिकयुद्धं, विचारधाराणां मध्ये संघर्षः। अहं देशानां मध्ये संघर्षं न वदन्नस्मि, व्यक्तीनां मध्ये संघर्षं न वदन्नस्मि, नागरिकतानां मध्ये संघर्षं न वदन्नस्मि, परन्तु विचाराणां संघर्षः प्रचलति। एतद् यद् बौद्धिकयुद्धमस्ति, एतस्मिन् बौद्धिकयुद्धे प्राचीनभारतस्य ये विद्वांसः आसन् ते एतेन एव बौद्धिकबलेन एव विश्वे जगद्गुरुस्थानं प्राप्तवन्तः आसन्। संस्कृतज्ञाः बौद्धिकबलेन विश्वमार्गदर्शनसामर्थ्यवन्तः आसन्। संस्कृतभारत्याः कार्यकर्तॄणाम् अस्माकं महदिदं किञ्चन उत्तरदायित्वम् अस्ति यत् भाविनि काले 10 वर्षानन्तरं स्यात्, 20 वर्षाणाम् अनन्तरं स्यात्, 30 वर्षानन्तरं स्यात्, 50 वर्षानन्तरं स्यात्, 100 वर्षानन्तरं स्यात्, कदा इति अहं न जानामि। कार्यारम्भस्य 33 वर्षाणि अभवन्। एतावता 33 वर्षेषु एव अस्माभिः बहु किमपि साधितमस्ति। इदानीं कार्यस्य वेगः आरम्भदशायां यथा न्यूनः भवति वेगः, क्रमशः वेगोत्कर्षः यथा भवति, एतेन वेगोत्कर्षेण अग्रिमदिनेषु अस्माकं विकासः, कार्यविकासः महता वेगेन भवेत्। 10, 20, 30 वर्षाभ्यन्तरे सम्भवतः अस्माकं इह शरीरत्यागात् पूर्वं वयं महत् किमपि वैचारिक परिवर्तनं द्रक्ष्येम, पश्येम। एतस्मिन् बौद्धिकयुद्धे यः विचारसङ्घर्षः विश्वे प्रचलति, एतस्मिन् विचारसङ्घर्षे भारतीयचिन्तनस्य प्राधान्यम् आवहति, भविष्यति। जगतः बह्वीनां समस्यानां परिहारः भारतीय ज्ञानपरम्परायाः कारणेन एव भविष्यति, अन्यत्र कुत्रापि प्रकाशः न लभ्येत। तर्हि तस्मिन् काले 10, 20, 30 वर्षाणाम् अनन्तरं जगतः सर्वासां समस्यानां कृते यः परिहारः संस्कृतेन दातव्यः भवेत्, तस्मिन् काले तं जगतः आवश्यकतां तां पूरयितुं संस्कृतभारत्या निर्णायकं पात्रम् ओढव्यं भवेत्। अथवा अस्माभिः एवं चिन्तनीयं, 20-30 वर्षाणाम् अनन्तरं यः कालः आगच्छेत्
तस्य कालस्य कृते वयम् इदानीं सज्जतां कथं कुर्याम? गत 33 वर्षेषु वयम् एकां कार्यपद्धतिं विकसितवन्तः। टेक्नालजी अस्माकं समीपे इदानीं तज्ञता अस्ति। एतद् उपयुज्य यत् तन्त्रम् इदानीं यन्त्रं तन्त्रम् इदानीं रचितवन्तः, एतद् आधारेण वयं 30 वर्षाणाम् अनन्तरं या परिस्थितिः आगच्छेत् तस्यां परिस्थितौ सर्वेषां मार्गदर्शनाय यादृशजनाः निर्मातव्याः, तादृशजनानां निर्माणस्य कार्यम् अस्माकमस्ति। वयं स्वयं शिवाजी भवितुं न शक्नुयाम, परन्तु जीजाबाई भवितुं शक्नुमः। शिवाजीनां निर्माणं कर्तुं शक्नुयाम। अत्र विद्यमानाः सर्वे वयं तथापि चिन्तयितुं शक्नुयाम। 20-30 वर्षाणाम् अनन्तरं यत् कार्यं करणीयं भवति तदर्थम् अग्रिम 10-20 वर्षेषु वयं परिश्रमं कुर्मः, स्वेदम् उत्पादयामः, अहोरात्रं कार्यं कुर्मः। तदेकचित्तेन भगवतः एतत् कार्यं वयं साधयिष्यामः। जगतः कृते संस्कृतं पाठयेम। चिन्तनं क्रियते चेत् समर्थ रामदासैव चिन्तनं करणीयम्। समर्थ रामदासः यदा लघु शिशुः आसीत्, सम्भवतः 5-6 वर्षीय आसीत्, प्रकोष्ठं गत्वा 8-12 घण्टाः यावत् द्वारं पिधाय उपविष्टवान् आसीत्। पितरः कुत्र अस्ति इति बहु अन्विष्टवन्तः। अन्ते ज्ञातवन्तः प्रकोष्ठे अस्ति इति। तं यदा बहिः आनीतवन्तः तदा पृष्टवन्तः, भवान् उपविश्य तत्र किं चिन्तयति स्म? सः उपविष्टः आसीत्। बहुकालम् एते दृष्टवन्तः। घण्टाः यावत् उपविष्टवान् आसीत्। 6 वर्षीय बालः। तं पृष्टवन्तः, किं चिन्तितवान् इति। प्रसिद्धवाक्यमस्ति, अहम् अद्य विस्मरामि, विश्वाची चिन्ता इति किमपि। सः विश्वस्य चिन्तां करोमि स्म इति। 6 वर्षीय बालः विश्वस्य चिन्तां करोति स्म। यतः तदानीन्तन कालः तादृशः आसीत्। मोगल आक्रमणेन हिन्दू समाजः पूर्णतः नष्टचेतनः आसीत्। सर्वत्र धर्मस्य ग्लानिः आसीत्। हिन्दू राजानः सर्वे आत्मसमर्पणं कृतवन्तः आसन्। तस्मिन् काले जनेषु स्वाभिमान धर्म भाव जागरणं करणीयम् आसीत्। अपि च शिवाजेः प्रतीक्षायाम् आसीत् सः। तस्य शिवाजेः मार्गदर्शनमपि कृतवान्। धर्म संस्थापन कार्यं कृतवान्। सः यत् 11 शिष्याणां यत् रचनां निर्मितवान्, सः 11 जनान् बोधितवान्, एकैकम् उक्तवान्। भवान् पुनः प्रथमं सः 11 जनान् बोधितवान्, पुनः एकैकम् उक्तवान्, भवान् 11 जनान् उपदिशतु, भवान् 11 जनान् उपदिशतु। पुनः तान् उक्तवन्तः, भवान् 11 जनान् उपदिशतु, 11 जनान् उपदिशतु। एवं सर्वः अपि अग्रे उत्तरोत्तरम् 11 जनानाम् उपदेशं धर्मजागरणं भावजागरणं कुर्यात् इति। अक्रा काय अक्रा एवं किमपि किञ्चन वाक्यमस्ति, ते जानीयुः मराठी भाषायाम्। अन्ते 11 गत्वा एवं एक सागर रूपं प्राप्नोति इति। तद्वत् तत् चैनल द्वारा तद् रचना द्वारा 11 जनानाम् उपदेशस्य तद् रचना द्वारा संपूर्ण भारते सः दक्षिणराज्यानि विहाय अन्य संपूर्ण भारते कश्मीर पर्यन्तं सर्वत्र धर्मसेवकानां रचनां कृतवान् आसीत्। शिवाजी यदा आग्रा कारागृहे बद्धः अभवत्, शिवाजी संभाजी द्वौ अपि, तदनन्तरं ततः मधुरपेटिकायां कारागृहात् बहिरागमनानन्तरं पुनः सिंहगढ़ पर्यन्तं पुणे पर्यन्तं सः केन आधारेण आगतवान्? एतेषां 11 जनानां या भक्तानां या रचना आसीत् तद् रचना द्वारा शिवाजी ततः एतावत् पर्यन्तं सर्वसैनिक गुप्तचर तेभ्यः आत्मानं रक्षित्वा आगन्तुं शक्तः अभवत्। तथा समर्थ रामदासस्य यत् शैशवे एव चिन्तनमासीत् विश्वस्य चिन्तनम् इति। अत्र उपविष्टाः एकैक संस्कृत भारती कार्यकर्ता अपि
एतादृशं वैश्विकचिन्तनम् एव कुर्यात्। यतः एतत् कार्यं तादृशं श्रेष्ठं वैश्विकं कार्यं, तदनुगुणम् अस्माकं सर्वेषां चिन्तनम् अपि वैश्विकं चिन्तनं भवेत्। पुनश्च करणीयकार्याणां तत्र अगाधता यावती अस्ति चेदपि गीतां वयम् अनुसरामः। गीतायां तत्र तत्र ये अंशाः उक्ताः तान् वयं सामान्य कार्यकर्तारः वयम् अस्माकं दैनन्दिन सामान्य दिनेषु सामान्य रूपेण तस्य क्रियान्वयनं कर्तुं प्रयत्नं कुर्मः पर्याप्तम्। प्रतिदिनं बहूनि गीतायाः श्लोकस्य प्रत्येकं पादः आदर्शभूतः अस्ति दैनन्दिनजीवने। उदाहरणार्थं चिकीर्षुः लोकसङ्ग्रहम् एकं वाक्यमस्ति, एकः पादः। लोकसङ्ग्रहं कर्तुं चिकीर्षुः कथं भवेत् इति तस्मिन् श्लोके आचरणं कृतम्। असक्तः भूत्वा फलविषये असक्तः भूत्वा यथा सक्तः जनः अग्रे गच्छति तथा कार्यं करोतु इति। तावदेव तत्र अत्यन्तं सरल। कश्चन फलापेक्षी स्वार्थी स्वकार्यसाधनाय इतर सूचनां विना स्वयं इनिशिएटिव् स्वीकृत्य स्वयं तत्र गच्छति। इदानीं मम भोजनं करणीयं, मम बुभुक्षा भवति, नाम भोजने अहं सक्तः आसक्तः, तर्हि केनापि मया वक्तव्यं न भवति भवान् गत्वा खादतु इति। गत्वा अहं यत्र आहारः अस्ति तत्र अहं गच्छामि, यतः अहम् आसक्तः, स्वयं गच्छामि। आसक्तः यथा स्वयं गच्छति तथा भवान् लोकसंग्रह चिकीर्षुः तया एव स्वप्रवृत्त्या आसक्तः कथं भवान् स्वयं कार्ये प्रवर्तते तया एव स्वयं प्रवृत्त्या भवान् अनासक्तः कार्ये प्रवर्तताम् तावदेव। तदा भवान् विद्वान्। इदानीं भवान् विद्वान् चेत् अविद्वान् यथा अविद्वान् आसक्तः प्रवर्तते, विद्वान् अनासक्तः तया एव वेगेन तेनैव वेगेन प्रवर्तताम्, तर्हि भवान् विद्वान्। अस्माभिः विद्वद्भिः भवितव्यं, संस्कृतज्ञैः लोकसङ्ग्रहः करणीयः। अनासक्तरूपेण वयं लोकसङ्ग्रहकार्ये यदि प्रवर्तामहे प्रथमलाभः, वयं कदापि निराशाः न भवामः, दुःखिताः न भवामः, पतिताः न भवामः, विमुखाः न भवामः। विमुखता, दुःखं, निराशता एतत् सर्वम् सक्तिकारणेन भवति। सक्तिः नास्ति चेत् कदापि दुःखं न भवति, निराशा न भवति, निरुत्साहः न भवति। लोकसङ्ग्रहः, लोकशिक्षणं, लोकसंस्कारः, कार्यत्रयम् अस्माकं। लोकसङ्ग्रहः जनानां सङ्ग्रहः, लोक नाम जन, जनानां सङ्ग्रहः। लोकशिक्षणं तेषां संस्कृतशिक्षणं। लोकसंस्कारः तेषां जनानां संस्कारः। कः संस्कारः? स्वार्थे एव मनसः केन्द्रम् अकृत्वा परार्थे केन्द्रं कुर्मः। स्वार्थ अविरोधेन परार्थ साधनं चिन्तयेत्। स्वार्थमपि भवति, परार्थमपि भवति। स्वार्थ विरोधेन विना, स्वार्थ अविरोधेन परार्थं साधयितुं शक्यते। दृष्टिकेन्द्रं स्वार्थेन परार्थे अद्भुतं साधयितुं शक्यते। एषः संस्कारः समाजाय दातव्यः। व्यक्तिकेन्द्रितचिन्तनं न समाजकेन्द्रितचिन्तनं, स्वार्थकेन्द्रितचिन्तनं न परार्थकेन्द्रितचिन्तनं। एवं व्यक्तिकेन्द्रस्थानात् समाजकेन्द्रत्वम् आनेतव्यं। तादृशी जीवनरचना आनेतव्या।
तादृशी समाजरचना आनेतव्या। समाजकेन्द्रित व्यक्तिकेन्द्रितं न, समष्टिकेन्द्रितं। समष्टिकेन्द्रित चिन्तनं, समष्टिकेन्द्रित अर्थव्यवस्था, समष्टिकेन्द्रित विकास व्यवस्था एवं नव विकास रचना अस्माभिः विश्वाय नव सिद्धान्तः दातव्यः। भारतीय चिन्तन आधारित सिद्धान्तः स एव भवेत् यत्र व्यक्तिकेन्द्रितत्वं न समष्टिकेन्द्रितत्वं। तो तादृशं संस्कारं वयं संस्कृतभाषा माध्यमेन दद्यामः। भाषायाः पाठनमात्रम् अस्माकम् उद्देशः न, भाषा साधनं साध्यं न, भाषायाः माध्यमेन वयं संस्कृत्याः संस्कारं दद्मः, दर्शनस्य भारतीय दर्शनस्य संस्कारं दद्मः, जीवन संस्कारं दद्मः, अपि च सर्वत्र पुनः पवित्रताम् आनयामः। एतदेव अस्माकं कार्यं। भाषा आनेतव्या, भाषा माध्यमेन पवित्रता आनेतव्या। मनः पवित्रं भवेत्, व्यवहारः पवित्रं भवेत्, जीवनं पवित्रं भवेत्, गृहं पवित्रं भवेत्, सार्वजनिक कार्यक्रमाः पवित्राः भवेयुः। सर्वत्र पुनः पावित्र्यम् आनेतव्यं। स एव संस्कारः, लोकसंस्कारकार्यम्। एतदर्थं संस्कृतमस्ति अस्माकं। संस्कृतभाषा माध्यमेन ज्ञानवितरणम् अपि च लोकसंस्कारः, एतत् कार्यद्वयम् अस्माकम् अस्ति। चिकीर्षुर्लोकसंग्रहम् इत्यनेन वाक्येन एतावन्तं विचारं वयं मनसि स्थापयित्वा प्रतिदिनं मम एतत् कार्यम्, आजीविकार्थम्, उदरपूर्त्यर्थं, कुटुम्बपोषणार्थं भौतिककार्याणि कतिचन करोमि अहं, कतिचन घण्टाः कुर्मः। परन्तु तदतिरिच्य अन्य समये यदि अस्माकं मनः एतादृश विशिष्टकार्येषु व्याप्तं भवति, अन्य कार्याणि कुर्वता एव कथं मनः परमे ब्रह्मणि लग्नं भवितुम् अर्हति इत्यस्य पौराणिक कथा भवद्भिः ज्ञायते। सा यदा नारदः गत्वा विष्णुं पृष्टवान् यत् भवान् यद्यपि अहं नारायण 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 इति आदिनं वदन् भवामि, मम रोम रोम अपि नारायण वदति, तथापि भवान् मां न आदरीकरोति, भवान् अन्य भवतः मनः अन्यत्र अस्ति, मम मयि नास्ति। तदा नारायणः उक्तवान्, भवान् भूमण्डले अमुक प्रदेशे अमुक ग्रामं गत्वा अमुक कृषिकं मिलतु। ततः पूर्वं भवान् एकं कार्यं करोतु। प्रथमं हस्ते भवन्तः कथां जानीयुः, दीपं गृहीत्वा एकं एतद् भूभ्रमणं प्रदक्षिणं करोतु। प्रदक्षिणं कृत्वा आगतवान्, इदानीं तेन गत्वा मिलतु। यदा प्रदक्षिणं कृत्वा आगतवान्, पृष्टवान् कतिवारं भवान् नारायण, एतद् दीपः न अवधानम् अत्र आसीत्, परन्तु सः कृषकः आदिनं कार्याणि कुर्वन्नपि नारायणमेव स्मरति स्म। एवम् अन्य कार्याणि कुर्वद्भिः अपि अस्माकं मनः अस्माकं ध्येये भवितुम् अर्हति। एवं प्रकारेण संस्कृतभारत्याः कार्यकर्तारः वयम् अस्माकं ध्येये मनः निधाय तदेकचित्ताः सन्तः यदि वयं साधनां कुर्मः, तर्हि अस्माकं जीवनं साधनामय जीवनं भवेत्। अस्माकं जीवनमपि पवित्रं, परिष्कृतं, संस्कारयुतं जीवनं भवेत्। तेन वयं बहु किमपि साधयितुं शक्नुयामः। ततोपि बहु किमपि कर्तुं न शक्यते, तद्वाक्यं स्मरतु। अभ्यासेऽप्य असमर्थोऽसि मत्कर्म परमो भव। किमपि न चिन्तयतु, मम कर्म मत्कर्म परमो भव, एतदेकं वाक्यं स्मरतु। आदिनम् अहं यद्यत् करोमि भगवतः कार्यं, संस्कृतभारती कार्यं भगवतः कार्यम्, अहम् एतस्मिन् मग्नः भवामि। तदपि अस्मान् उद्धरिष्यति, अन्यत् किमपि न कुर्मः चेदपि। परन्तु एवं वयं सामान्याः इत्यपि चिन्तनीयं नास्ति। यावत् पर्यन्तम् आञ्जनेयः स्वस्य सामर्थ्यं न ज्ञातवान्,
तावत्पर्यन्तम् आञ्जनेयस्य महत्त्वं केऽपि न जानन्ति स्म, स्वयं सः अपि न जानाति स्म। अपि च तस्य जीवनस्य आरम्भः अपि आञ्जनेयरूपेण, तावत्पर्यन्तं सः वानरमात्रम् आसीत्, परन्तु आञ्जनेयरूपेण तस्य महत्त्वस्य आरम्भः तस्मात् क्षणात् अभवत् यस्मिन् क्षणे सः स्वस्य शक्तिम् अभिज्ञातवान्। अत्र विद्यमानाः वयमपि अस्माकं शक्तिं यदि अभिज्ञास्यामः, आम् अहं शक्तः सर्वशक्तः इति चिन्तयामः, न तु अहं दुर्बलः, न तु अहं किं कर्तुं शक्नुयाम्, अहं सामान्यः, बहु किमपि कर्तुं न शक्नुयाम्, मम लिमिटेशन्स् सन्ति, मम सीमाः सन्ति, मम समस्याः सन्ति इति एवं चिन्तनं कुर्मः। लघुपरिधिं वयमेव स्थापयामः, निश्चयेन वयं तस्मिन् लघुपरिधौ एव भवेम, निश्चयेन वयं सामान्याः तिष्ठेम, निश्चयेन वयं लिमिटेड् कार्यकर्तारः भवेम। परन्तु अहं ब्रह्मास्मि इति यदि भारतीय दर्शनानुसारं यदि चिन्तयति, अहं ब्रह्मास्मि सर्वशक्तः, नव सृष्टिं कर्तुं शक्नोमि, नव निर्माणं करिष्यामि, तस्य ब्रह्मणः कार्यं करोमि, अहम् असामान्यः इति वयम् असामान्यचिन्तनं कुर्वन्तः वयम् एतत् कार्यं कुर्याम इति एतदेव संस्कृतभारती अस्मत्तः सर्वतः अपि संस्कृतमाता अपेक्षां करोति। जगज्जननी ताम् एकामेव अपेक्षां करोति अत्र विद्यमानानाम् अस्माकं सर्वेषां सकाशात्, यत् वयम् असामान्यचिन्तनं कुर्मः, सर्वशक्ताः इत्येव चिन्तनं कुर्मः, नवनिर्माणस्य स्वप्नान् पश्यामः, तदर्थं साधनामयजीवनं कुर्मः, सर्वविधकष्टानि सहामहे। किञ्च यत् कार्यं वयम् अत्र इदानीं कुर्वन्तः स्मः तस्य बहुविधमहत्त्वानि, अहं यत् वैश्विकस्तरे भाविनि काले यत् परिवर्तनं भवेत् तत् दूरगामी विषयम् उक्तवान्। सद्यः समीपवर्ति विषयं चिन्तयति चेदपि इदानीं यत् आनुकूल्यं भारतदेशे अपि परिवर्तनं यत् सर्वं जायमानमस्ति, भवन्तः पश्यन्ति प्रतिदिनं वार्तासु, तस्मिन्नेव प्रसङ्गे चिन्तयतु, अत्र अमेरिका देशे एवं सहस्रशः जनाः संस्कृतभाषिणः। अहम् एकम् उदाहरणं वदामि। यदा अस्माकं 2000तमे वर्षे अलकनन्दा शिबिरम् अभवत्, अलकनन्दा शिबिर प्रथम 10 दिनानाम् आवासीय प्रशिक्षण शिबिरम् अमेरिका देशे। तदनन्तरं तत्र भारत टाइम्स ऑफ इंडिया अथवा टाइम्स ऑफ इंडिया पत्रिकायाम् इति अहं चिन्तयामि, अथवा एशियन् आज तक गुरुकुला गोस् टू वेस्ट इति एकं लेखनम् आगतं। गुरुकुला गोस् टू वेस्ट इति तदेकलेखनात् तद् एकं लेखनं अलकनन्दा शिबिरस्य वर्णनम् आसीत्, कथं प्रशिक्षणशिबिराणि पुनः संस्कृतभारत्याः कार्याणां 95 मध्ये कार्यारम्भः भवतु, 5 वर्षेषु अत्र कथं शिबिराणि सर्वाणि प्रवृत्तानि, अपि च एतद् आवासीयशिबिरं कथमासीत् इत्यादि तत्र वर्णनमासीत्। तस्य लेखनस्य एतावान् प्रभावः अभवत् यत् सामान्यतः एकपत्रिकायाम् आगतम् अन्यपत्रिकासु न प्रकाशयन्ति, परन्तु तस्य लेखस्य अनुवादं कृत्वा सर्व भारते बह्वीषु पत्रिकासु प्रकाशनं कृतवन्तः। महान् उत्साहः सर्वत्र निर्माणम् अभवत्। एतदर्थं तस्य उल्लेखम् अत्र कृतवान् यत् एकैकं 1986 मध्ये नासा तत्र डॉक्टर रिक ब्रिक्स AI मैगजीन् इति या अत्र अमेरिका देशस्य पत्रिका एसोसिएशन फॉर आर्टिफिशियल इंटेलिजेंस इत्यस्य अमेरिकन एसोसिएशन फॉर आर्टिफिशियल इंटेलिजेंस इति संस्थायाः मुखपत्रिका, तस्य स्प्रिंग इश्यू मध्ये 1985 स्प्रिंग इश्यू मध्ये
संस्कृत कंप्यूटर् विषये एकं लेखनं प्रकाशितम् अभवत् अमेरिका मध्ये। तस्य एतावत् परिणामः इदानीमपि अस्ति भारते सर्वत्र। कंप्यूटर् कृते संस्कृतं, कंप्यूटर् कृते युवजनाङ्गे एका आशाभावना उत्पन्ना, छात्रसंख्या अधिका अभवत्। एवम् अमेरिका मध्ये यद्यत् भवति तस्य प्रतिध्वनिः विश्वे सर्वत्र भवति, न केवलं भारते। भवन्तः जानन्ति तत्। अतः भवन्तः इदानीं कीदृशस्थाने उपविष्टवन्तः सन्ति इति तस्य महत्त्वं भवन्तः जानन्ति, मम अपेक्षया अधिकम्। अत एव भवन्तः अत्र आगत्य सुदृढाः अभवन्। तर्हि एतादृशे स्थाने उपविष्टवतां भवताम् उत्तरदायित्वमपि अस्ति जगतः कृते प्रेरणादानस्य। तथा कार्यं करणीयम् अत्र, येन जगति सर्वत्र एतस्य प्रतिध्वनिः, प्रतिस्पन्दः, प्रतिबिम्बः, तरङ्गाः उत्पन्नाः भवेयुः। तादृशं महत् कार्यम् अस्माभिः सर्वैः स्वीकरणीयं, स्वीक्रियमाणमस्ति। अस्माकं सर्वेषां चिन्तनम् अपि बहु सम्यक् प्रचलति। केवलम् इदानीं किञ्चित् अधिकश्रमः करणीयः, अधिकशक्तिः स्थापनीया, किञ्चित् अधिकवेगेन कार्यं करणीयं, किञ्चित् महत् चिन्तनं करणीयं। श्रमः भवति, दिनस्य अन्ते श्रमः भवति। एका रात्रि निद्रा कृता चेत् अग्रिमदिने पुनः शक्तिः आयाति, चिन्ता नास्ति। कोऽपि मृतः न भवति। इदानीं प्रशिक्षणवर्गे वयम् एतावत् कार्यं कृतवन्तः, तेन किम् एकवारं श्रमः अभवत्, एकदिनं निद्रा कृता, अनन्तरदिने पुनः फ्रेश् भवति, तावदेव। तथा वयं सर्वेपि कार्यं कर्तुं शक्नुमः। कदाचित् अधिकम् एतद् भवति चेत् भासेत, एकक्षणं भासेत, न पुनः एतद् न शक्यते, एतद् अन्तिमं। परन्तु एकवारं किञ्चित् विश्रान्तिं करोतु, अनन्तरदिने पुनः उत्साहः। ह्यः रात्रौ ममापि मनसि सायं बहु श्रान्तिः, बहु। परन्तु अद्य प्रातःकाले अहं पश्यामि मम उत्साहः अस्ति मम। इदानीम् इतोपि भवन्तः यदि समयः भवति तदपि भाषणं कुर्वन्ति, इतोपि एकघण्टाम् उपविशन्ति चेदपि भाषणं कर्तुम् उत्साहः न वा? अहम् एतदर्थम् उक्तवान्, यदा कदापि अस्माकं कार्यं किञ्चित् अधिकं भवति चेत् ओ श्रान्तः, पुनः समाप्तं, इतः परं न शक्यते, बहु अभवत्, एवं सर्वं भासेत। तत्सर्वं क्षणिकं, तत् शाश्वतं न। मनः किञ्चित् विश्रान्तिं करोतु, कार्यपरिवर्तनं करोतु, पुनः उत्साहः भवति, पुनः कार्यं कर्तुं शक्यते। एवं पुनः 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 आत्मानम् उत्साहवन्तं कृत्वा अधिकाधिकं कार्यं कुर्मः, तर्हि एतेन शरीरेण अस्मासु सर्वैरपि स्वस्य शरीरस्य द्वारा इतोपि 10 गुणम् अधिकं कार्यं कर्तुं शक्नुयामः। वयम् इदानीम् अस्माकं तत्र केपासिटी जनरेशन्, विद्युत् जनरेशन् कर्तुं बहु सामर्थ्यमस्ति, तद् फुल् केपासिटी इदानीं कार्यं न करोति। अस्माभिः तस्य उपयोगः करणीयः, इतोपि अधिकं कार्यं कर्तुं शक्यते। तदर्थम् अधिकाधिकसमर्पणं चिन्तनीयं, तावदेव। समयसमर्पणम् अधिकं भवेत्, धनसमर्पणम् अधिकं भवेत्। वयमपि तत् कुर्मः, अन्यान् अपि तदर्थं प्रेरयामः। अस्माभिः कार्यद्वयमेव करणीयमस्ति। स्वयम् अस्माभिः उन्मत्तैः भवितव्यम्, अन्येषामपि उन्मादः उत्पादनीयः। स्वयं पागल् भवतु, अन्यानपि पागल् करोतु, अन्यत् किमपि करणीयं। यदि पागल् भवति, उन्मत्तः भवति, तर्हि लज्जायाः, भयस्य कारणमेव नास्ति, शान्तेः कारणं नास्ति। एवं संस्कृतोन्मत्ताः भवेम, संस्कृतसम्भाषणोन्मत्ताः भवेम, संस्कृतकार्योन्मत्ताः भवेम, संस्कृतज्वरपीडिताः भवेम, संस्कृतकार्यदीक्षिताः भवेम। संस्कृतार्थम् अहर्निशं कार्यचिन्तनं, कार्यकरणम्, एतदेव अस्माकं शेषजीवनम् इति एतावदेव निवेद्य विरमामि।